पुंडरीकाक्षाय नमो नमः। तिराश्रम्यां ओम आत्मविश्वाय नमः। ओम माधवाय नमः। ओम नारायणाय नमः। ओम गोविंदाय नमो नमः। हस्तो वृक्षाय अथ हस्तो जलमाताय। दिव्य सहस्र नामना रुद्र साप विमोचन मंत्रस्य महादेव ऋषिः अनुष्टुप छंदः श्री रुद्रा रुद्रः शक्तिः देवता सुरेशः शरणं सर्मेति बीजं अनंतो भूत भुग भोक्तीति शक्तिः सुरेश्वरायेति कीलकं रुद्र साप विमोचने विनियोगः। जल गिरा दीजिए। ओम क्लीं ह्रां अंगुष्ठाभ्यां नमः। ओम ह्रीं तर्जनीभ्यां नमः। ओम मध्यमाभ्यां नमः। ओम ह्रैं अनामिकाभ्यां नमः। ह्रौं कनाष्टिकाभ्यां नमः। ओम ह्रः करतलपृष्ठाभ्यां नमः। ओम क्लीं ह्रां हृदयाय नमः। ओम ह्रीं शिरसि स्वाहा। ओम शिखायै वो फट। ओम रौ कौचाय हुं। ओम नेत्रत्रयाय वो फट। रंग अस्त्राय फट। तमाल श्यामल तनम पीतकौशेयवाससं वर्णमूर्ते महिं देवं ध्यायेन्नारायणं विभुं लङ्कृथित्यात्मकं गन्धं समर्पयामि। रक् आकाशपुतं पुष्पं समर्पयामि। वाक्अमृतात्मकं धूपं समर्पयामि। रंग तेजात्मकं दीपं समर्पयामि। वाक्अमृतात्मकं नैवेद्यं समर्पयामि। सर्वात्मकं मंत्रपुष्पाञ्जलिं समर्पयामि। श्री विष्णुदेवे नमः। ओम क्लीं ह्रां ह्रीं रूं रैं ह्रः स्वाहा। अस्य श्री विष्णोर् सहस्रनामस्तव रुद्र शाप विमुक्ता भव इति सम्प्रार्थ्य लिंगमुद्रां प्रदर्शयेत्। पुनः हस्ते जलमादाय अस्य श्री विष्णोर् दिव्य सहस्रनाम स्तोत्रस्य भगवान् वेदव्यास ऋषिः अनुष्टुप छन्दः श्री कृष्णः परमात्मा देवता अमृतांशुभौ भानुर्निबीजं देवकी नन्दनः सृष्टेति शक्तिः त्रिसामा सामगः सामेति हृदयम् शंखवृन्दं चक्रेति कीलकं सार्धधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणिरक्षोभ्येति कवचम् उषोभणो देवतः श्री विष्णुनित्यर्थे लक्ष्मीनस्तनपाठे विनियोगः। उद्भवाय अंगुष्ठाभ्यां नमः। शोभनाय तर्जनीभ्यां नमः। देवाय मध्यमाभ्यां नमः। उद्भवाय नामिकाभ्यां नमः। शोभनाय कनिष्ठिकाभ्यां नमः। देवाय करतलपृष्ठाभ्यां नमः। ओम सुवृतः सुमुखः सूक्ष्मज्ञानाय हृदयाय नमः। सहस्रमूर्धाभिषेकाय ऐश्वर्याय श्री स्वाहा। सहस्राक्षसप्तैशकाय घटाय सामा सामकः सामबलाय कवचाय हुं। रथाङ्गपाणिरक्षोभ्याय दिशे दिशे कवचाय सार्धधन्वा गदाधर विद्याय हस्ताय ऋतुसुदर्शनः कालः पुष्पगर्गे भक्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं
लक्ष्मीकान्तं कमलनयनं योगविद्यागम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम्। चक्रम सकिरीटकुण्डलम् सापीतावास्तां सरसीरुहेक्षणम् सहारवक्ष स्थलकौस्तुभश्रियम् नमामि विष्णुं शिरसा चतुर्भुजम्। विष्णवे परमात्मने नमः। यस्य स्मरणमात्रेण जन्म संसार बन्धना विमुच्यते। नमस्तस्मै विष्णवे प्रविष्णवे नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपाय विष्णवे प्रविष्णवे वैशम्पायन उवाच सुत्वारमानशेषेण पावनानि च सर्वतः। युधिष्ठिरशान्तनवं पुनरेवाभ्यवाचत युधिष्ठिर उवाच एकं दैवतं लोके किमु वाप्येकं परायणम् सुवन्ताकं प्रवर्चन्तः प्राहुर्मानवाशुभम्। को धर्मः सर्वधर्माणां भवतः परमो मतः यज्ञपमुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं सुवर्णामशास्त्रेण पुरुषसुस्थितः त्वमेव चार्चयन् नित्यं भक्त्या पुरुषतमभ्ययम्। ध्यानस्तमश्चैव यजमानस्तमेव च अनादिर्जनं विष्णुं सर्वलोकमहेश्वरम्। लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनम्। लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् ईशमे सर्वधर्माणां धर्मोऽधिगतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवै चेरञ्चरन् सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम्। दैवतं देवतानां च भूतानां योऽव्ययः पिता यदा सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य रूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः पृथिवी परिगीतानि तानि वक्ष्यामि भूतये ॐ विष्णुं विस्फुर्वषडकारो भूतभव्यभवत्प्रभुः भूतकृतभूतभृतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहः वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवः सार्वभौमभूतादिनिरव्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरेश्वरः स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्मरः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो वरप्रभुः विश्वकर्मा मनोत्वष्टा स्थविष्ठस्थविरो ध्रुवः आग्राय शाश्वतः कृष्णो लोहिताक्षः प्रदर्शनः
कुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदा प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुरादर्शः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं सर्वमेश्वरेता प्रजाभवः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वातिरच्युतः शिखा कपिरमेयात्मा सर्वयोगविनिःश्रितः वसुर्वसुमना सत्यः समात्मा संहितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः सुविस्रवाः अमृतः शाश्वतस्थाणुर्बरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दष्टुर्चतुर्भुजः राजशुरभोजनं भोक्ता शैशुर्जगदादिजः अनघो विजयो जेता विश्वयो निर्शुचिस्रुवः उपेत्रो आमनः प्रांशुरमोघासुरर्जितः अतीन्द्रः सन्द्रः धर्मो धृजाता नियमो यमः वैद्यो वैद्यसदायोगी वीरः मातरो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमान् अमी आत्मा महाधृतः महेश्वासो महीभर्ता श्रीनिवासः सतां गतिभिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुवर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्यो सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यपराक्रमः निमिषो निमिषहस्रगवे वाचस्पतिरुरारथी अग्रग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपाः आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः संवर्तको वहनिर् अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वदृग्विश्वविख्युः सत्कर्ता सत्कृतः साधुर्जगुर्नारायणो नरः असङ्गेयो प्रमेयात्मा विशिष्टशिष्टकृच्छ्रुतिः सिद्धार्थ सिद्ध संकल्पः सिद्धिदः सिद्धि साधनः वृषाहि वृषभो विषुडर्वृषभवावृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुवयो दुर्धरो वाग्मे महेन्द्रो वसुतो वसुः नैकरूपो बृहद्रूपः सिपिविष्टप्रकाशनः रूपस्ते ज्योतिषिधरः प्रकाशात्मा प्रतापनः स्पष्टाक्षरो मन्त्रश्चन्द्रांशु भास्करद्युतिः अमृतं सुलभो भानुः शशबिन्दुः सुरेश्वरः खदं जगतः सेतुः सत्यधर्मः पराक्रमः
भूतभव्यभवन्नाथः पवनः पावनो नरः कामः कामकृतकान्तः कामः कामप्रदप्रभुः युगादिकृतयुगावृतो नैकमायो महाशनः दृश्यो व्यक्तरूपश्च सहस्रजितनन्दजित इष्टो विशिष्टशिष्टिष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महेधरः अच्युतः प्रतितः प्राणः प्राणदो आशुवानुजः अपां निधिर्दिष्ठामन् अप्रमत्तः प्रतिष्ठितः स्कन्धः स्कन्धरो धूर्यो वरदो आयुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौर्यजनेश्वरः अनुकूलः सतावर्तः पद्मे पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृतः महर्षिरिद्धो वृद्धात्मा महाक्षो गरुडध्वजः अरुणसरवो भीमः समयज्ञो हरिर्हरिः सर्वलक्षणलक्षणीयो लक्ष्मीवान् समितिञ्जयः भिक्षणो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो महावेगामितासनः उद्भवक्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धे परमस्पष्टः तुष्टः पुष्टः सुवेक्षणः रामो विराजो मार्गोनेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्रमणः प्राणदः प्रमणः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतु सुदर्शनः कालः परमेशे परिग्रहः ग्रह संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं वेगमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विणस्तविष्टो भूर्धर्मयुको महामखः नक्षत्रनेमि नक्षत्रे क्षमः क्षामः समीहनः यज्ञैर्यो महेद्यस्य क्रतु सत्रं सतां गतिः सर्वदर्शे विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमः सुकृता सुमुखा सूक्ष्मः सुभूषा सुपदा सुहृता मनोहरोचितक्रोधो वीरबाहुर्विदारणः स्वावशो व्यापी नैककर्मकृता वत्सरो वत्सरो वत्से रत्नगर्भो धनेश्वरः धर्मकृत धर्मे असच्चरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः भवस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानिगम्यः पुरातनः शरीरभूतभृतभोक्ता कपीन्द्रो भूरिदक्षिणः सोमपूर्णपदा सोमः पुरुषोत्तमः विनयो जयः सत्यं शम्भो दासार्हः सात्वतां पते देवो वेनयिता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिर्लात्मानां महोदतिशयोऽन्तकः अजो महार्हर्वाभाव्यो जिताविग्रहः प्रमोदनः आनन्दो नन्दनो
महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः श्रीपतस्ते तदा दक्षो महासिंहः कृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदे गुह्यो गभीरो गहन गुप्तश्चक्र गदाधरः वेदासाङ्गोदिता कृष्णो दृढं सङ्कर्षणोच्युतः करुणो वारुणो वीक्षः पुष्कराक्षो महामना भगवान् भगानन्दे वनमालीहरायुधः आदित्यो ज्योतिरादित्य सहस्रुर्गति सत्तमः सुगन्धाखण्डपरशुर्गारुडो द्रविडप्रदः दिवि स्पृक्ष सर्वदृग्व्यासो वाचस्पतिर्यो निजः संन्यास कृच्छमः शान्तो निष्ठा शान्तिः परायणम् मोहितो गोपतिर्गोप्त्या वृषभाक्षो वृषप्रियः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीवदाम्बरः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः विजितात्मा विधेयात्मा सत्कृच्छिन्न संशयः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अनिरुद्धो प्रतिरथः प्रद्युम्नो मितविक्रमः लोकात्मा त्रिलोकेशः केशवः केशिया हरिः अनिर्देश वपुः विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृतब्रह्मा ब्रह्मविवर्धनः रामविद् ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजामहोरगः महाक्रतु महायज्वा महायज्ञो महाहविः काव्यसप्रियस्तोत्रम् स्तुतिस्तोत्रारणप्रियः पूर्णपूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तेटकरो वसुदेतापशुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमसाहविः सदगते सत्कृते सत्ता सद्भूते सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः समामनुः भूतावासो वासुदेवः सर्वासुरिनरो नरः दर्पः दर्पदो दृप्तो दुर्धरोऽथा पराजितः विश्वमूर्तिर्महामूर्तिः दिक्तमूर्तिरमूर्तिमान् अनेकमूर्तिमप्यक्तः शतमूर्तिर्सनातनः एकोनैकासमः यत्तदपदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गशङ्कराङ्गदे धीरः विषमः शून्यो धृताधीरश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृता मेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतामरः ग्रहो
चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकवान् समावर्तो निवृत्तात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा शुभाङ्गो लोकसारङ्गः सुतन्तुस्तन्तु वर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दरो रत्नलाभः सुलोचनः अर्को वाचननः शृङ्गे जयन्तः सर्वविजये सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुन्दः पर्जन्यः प्रापणोनिलः अमृतांशोऽमृतः वपुः सर्वज्ञः सर्वतोमुखः सुलभः सुप्रदा सिद्धः शत्रुजित्शत्रुतापनः क्रोधं वर्धरो स्थराजूढर्लाम्बिसूदनः सहस्राजे सप्तजिह्वः सप्तधा सप्तवाहनः मूर्तिर्नघो चिन्त्यो भयकृद्भयनाशनः अरुर्बृहत्कृतः स्थूलो गुणभण्डर्गुणो महान् अधृतः स्वधृतः स्वस्य प्राग्वंशो वंशवर्धनः भारकृतगतितो योगे योगेश सर्वकामदः आश्रमः श्रवणं क्षामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डोदमयितारमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रार्य प्रियार्योऽहं प्रियकृत् प्रीतिवर्धनः विहाय सकलज्योतिः सुरुचिहुतभुक्तिभुः रविर्विलोचनः सूर्यः सवितारविलोचनः अहन्तो हुतभुक्भोक्ता शुभदो नैकचोग्रजः अनिर्विष्टः सदा वर्षे लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्तिकः स्वस्तिकृत् स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्राकुण्डले चक्रे विक्तं विरुजितशासनः सप्तातिकः सप्तसहः शिरीष सर्वरेकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमणवरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःखसनाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तासिर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन्म भीमो भीम भीम पराक्रमः जनो जन्म जन्मादिर्भीमो भीम पराक्रमः निलयो धाता पुष्कराश प्रजागरः उद्गारप्रदाचारः प्राणदः प्रवणः प्रणः प्रमाणं प्राणनिलयः प्राणभित् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्ममृत्यो जरादिनः भुवः स्वस्थदातारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञा यज्ञयो यज्ञवाहनः यज्ञविधि यज्ञकृत यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत यज्ञगुह्या अन्नमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नन्दनः स्रष्टा
पदभ्रष्टां माताहीनं च यद् भवेत् तत्सर्वं